सर्वदेवकृत लक्ष्मीस्तोत्रम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम् सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी राजराजेश्वरि अधिदेवी त्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका स्वर्गे च महालक्ष्मीस्त्वं मर्त्यलक्ष्मी च भूतले वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोकुले राधिका स्वयं रासे रासेश्वरी त्वं च बृन्दावने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्रचन्दनकानने विरजाचम्पकवने श्रुतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवता सर्वाः मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति श्रीलक्ष्मीस्तवं पुण्यं सर्वदेवैः शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यामति सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरञ्जीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनीं भ्रष्टराज्यो लभेत् राज्यं भ्रष्टस्त्रीर्लभेत् श्रियं हतबन्धुर्लभेत् बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वतधर्ममोक्षसुहृत्पदम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वतधर्ममोक्षसुहृत्पदम् सर्वमङ्गलदं स्तोत्रं
శోకసంతాపనాశనం హర్షానందకరం శాశ్వద్ధర్మ మోక్షసుహృత్పదం. ఇది శ్రీ సర్వదేవకృత లక్ష్మీ స్తోత్రం. శ్రీ శివకామాక్షి శ్రీ విద్యాపీఠము